नमस्ते। सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। अतिवृष्टिं विगणय्य लक्षशः हैन्दवविश्वासिनः कर्कटक अमावासी तर्पणमिति पितॄणां मोक्षपुण्यकर्माणि आचरन्ति स्म। तिरुविदाङ्गूर् देवस्वं संघः बलितर्पणार्थं विपुलानि सौकर्याणि भक्तेभ्यः कृतवन्तः आसन्। अनन्तपुरी परशुरामस्वामी देवालये 45 सहस्राधिक भक्ताः आगताः आसन्। ईदृशरीत्या वर्कला पावनाशं सागरतीरे 30 सहस्राधिकाः भक्ताः, कोल्लम समाजे तिरुविल्लावारं सागरतीरे 8 सहस्राधिक जनाः पितृकर्माणि आचरन्ति स्म। उत्तर केरले वयनाड जिल्लायां तिरुनेल्ली महाविष्णु संकेते, कासरगोड जिल्लायां तृक्कण्णाव शिव देवालय संकेते, मलप्पुरम जिल्लायां तिरुनावाय देवालय संकेते च भक्ताः पितृकर्माणि अनुष्ठितवन्तः। वन्दे भारत इति रेल यानेषु यात्रिकाणां कृते सर्वेषु निस्थानेषु तात्कालीन आरक्षण सौकर्याणि कृत्वा दक्षिण रेल्वे संघः एतद्वारा रेल यानानि निस्थानगमनस्य 10 निमेषात् पूर्वं यात्राचिट्टिकानि पञ्जीकर्तुं शक्यन्ते। गुरुवारात् आरभ्य चेन्नई मेखलासु यात्रां कुर्वत्सु 8 वन्दे भारत यानेषु नूतन सुविधा प्राबल्ये अस्ति इति अधिकृताः निवेदयन्ति स्म। धन्यवादः।